ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहरदिवन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र कर्मकर्तृतिं प्रकरणं पठन्तः स्मः। प्रकरणस्य अस्य अस्माकं क्रमे तत्र चतुर्थः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे आदौ तावत् तपस्तपः कर्मकस्यैव इति सूत्रं वयं पठितवन्तः। तत्र तपः कर्मकस्य एव तप इति धातोः कर्ता कर्मवत् स्यात् इति सूत्रस्य अर्थः अस्माभिः दृष्टः। तत्र कर्मवत् कर्मणा तुल्यक्रियः इत्यनेन कर्मवद्भावः अत्र न प्राप्तः भवति इति एतदर्थमग्रे उक्तं मूले यद्विध्यर्थमिदम् इति। ततः वृत्तिकारस्तु व्यर्थ एव इति वृत्त्यनुसारिणः इत्युक्तं, परन्तु भाष्ये तु एवकारात् इदं सूत्रं नियमार्थम् इत्युक्तम् इति व्याख्यात्रा शब्देन्दुशेखरस्य उद्धरणं प्रदाय अस्माकं कृते सूचितम्। ततः तप्यते तपस्तापसः इति उदाहरणं दृष्टम्। अर्जयति इति तस्य अर्थः उक्तः। तदनन्तरं च लुङि तपोनुतापे च इति चिणनिषेधः अपि स्मारितः। अतः चिण् न भवति सिजेव भवति, तस्यापि झलुझलि इत्यनेन लोपः भवति, अतप्ता इति रूपं भवति। ततः दलप्रयोजनं दृष्टं, दलकृत्यं दृष्टं। तपः कर्मकस्य इति किम्? उत्तपति सुवर्णं सुवर्णकारः इति तत्र तपः कर्मकत्वं न भवति तपधातोः इति कृत्वा अत्र कर्मवद्भावः न जातः। ततः न दुः स्नुनुमां यक्षिणौ इत्यत्र स्नु अपि च नम् इति द्वयोः धात्वोः उदाहरणानि अपि उक्तानि। प्रस्नुते इत्येकं लटि, ततः प्रास्नाविष्ट प्रास्नोष्ट इति लुङि च रूपद्वयं दृष्टं विकल्पेन। ततः नम प्रह्वत्वे इत्यस्यापि उदाहरणमग्रे दृष्टं। नमते दण्डः यक्षिणौ तु न भवतः। प्रस्नुते प्रास्नाविष्ट प्रास्नोष्ट इत्यत्रापि नमते दण्डः अनंस्ता दण्डः इत्यत्रापि यक्षिणौ क्रमशः न भवतः। अपि च अन्तर्भावितरण्यर्थः अत्र नम् इति धातुः भवति इति उक्तं। स्नु इत्यत्रापि तथैव इति व्याख्यायाम् उक्तम्। ततः वार्तिकम् अस्माभिः पठितं। यक्षिणोः प्रतिषेधे हेतुमण्णि श्रीब्रूयाम् उपसङ्ख्यानम् इति। दुः स्नुनुमां यक्षिणौ इत्यत्र यक्षिणोः एव प्रतिषेधः न वक्तव्यः, तत्र अन्येपि केचन परिगणनीयाः। तत्र हेतुमण्णि श्रीब्रूयां तत्र उल्लेखः कर्तव्यः। तेन कारयते अचीकरत् उच्छ्रयते दण्डः उदशिश्रियत इत्यादीनि सिद्ध्यन्ति। चिण्वदिट् तु स्यादेव इत्युक्तं। कारिष्यते उच्छ्रायिष्यते इत्युक्तं तत्र इति अपि उदाहरणं दत्तं। ब्रूधातोः तु ब्रूते कथा इति। लटि अवोचत इति च लुङि रूपम् उक्तम्। भारद्वाजशिष्याः तु एतद् वार्तिकं किञ्चित् भिन्नप्रकारेण पठन्ति। तत्र अन्येषामपि केषाञ्चन धातूनां विषयाणां वा अन्तर्भावं कुर्वन्ति। अतः तेषां मते अस्माभिः वार्तिकम् इत्थं पठितं। णिशन्थि ग्रन्थि ब्रूयात्मने पदाकर्मकाणाम् उपसङ्ख्यानम्। तस्य क्रमशः उदाहरणानि दृष्टानि। पुच्छम् उदस्यति उत्पुच्छते गौः
अन्तर्भावनिर्थतायाम् उत्पुच्छयते गाम्, पुनः कर्तृत्वविवक्षायाम् उत्पुच्छयते गौः इति उदाहरणं भवति इति तत्र व्याख्यासहितं पठितं। लुङि तु उदपुपुच्छता इति पठितं। ततः यक्चिणोः प्रतिषेधात् छप्चङौ भवतः इति क्व उत्पुच्छयते इत्यत्र उदपुपुच्छता इत्यत्र च क्रमशः। तदनन्तरं शन्थिग्रन्थ्योः आधृषीयत्वात् निजभावेऽपि ग्रहणम् इति तत्र तयोः ग्रहणस्य चारितार्थ्यम् अथवा सार्थक्यं दर्शितं। ततः ग्रन्थतिग्रन्थं शन्थतिमेखलां देवदत्तः शन्थते ग्रन्थः अग्रन्थिष्ट शन्थते अश्रन्थिष्ट इत्यादीनि उदाहरणानि दृष्टानि। क्रय्यादिकयोस्तु श्रथ्नीते ग्रथ्नीते स्वयमेव इति उदाहरणं तत्र ज्ञेयम् इत्यपि उक्तं। विकुर्वते सैन्धवाः वल्गयन्ति इत्यर्थः। एतत् आत्मनेपदाकर्मकाणाम् उदाहरणमिदं दत्तं। तत्र आत्मनेपदविधानमपि स्मारितं। वेः शब्दकर्मणः अकर्मकाच्च इति तं भवति इति। ततः उक्तम् अन्तर्भावनिर्थस्य पुनः प्रेषणत्यागे विकुर्वते सैन्धवाः इत्युक्तं। ततः व्यकारिष्ट व्यकारिषातां व्यकारिषत व्यकृत व्यकृषातां व्यकृषत इत्यादीनि विकल्पसहितानि उदाहरणानि लुङि अपि दृष्टानि इति एतावत् पर्यन्तः भागः अस्माभिः गते पाठे सविस्तरं पठितः। अयम् अस्मत्क्रमे अस्य प्रकरणस्य तत्र चतुर्थः पाठः प्रवृत्तः अभूत्। अधुना तावत् अस्माकं क्रमे प्रकरणस्यास्य पञ्चमः पाठः आरब्धो भवति। पञ्चमः अन्तिमश्च पाठः अयम्। तत्र अग्रिमं सूत्रम् अस्माभिः पठनीयं वर्तते। तार्तिकीकमेव सूत्रं वर्तते। कर्म कर्तृसम्बद्धमेव वर्तते। तत्र व्याख्याता इङ्गितं करोति कुषिरञ्जोः अनयोरिति। मूले सूत्रं पठामः। कुषिरञ्जोः प्राचां शन्परस्मैपदं च इति। एवं खलु। तत्र कुषिरञ्जोः इति षष्ठीविभक्तेः द्विवचनान्तं भवति। प्राचाम् इति षष्ठीविभक्तेः बहुवचनान्तं भवति। श्यन् इति विधीयमानं प्रथमान्तं भवति। परस्मैपदम् इत्यपि विधीयमानं प्रथमान्तं भवति। च इति अव्ययपदं भवति। कुशिश्च रञ्ज च कुषिरञ्जौ तयोः कुषिरञ्जोः इति इतरेतरयोगद्वन्द्वः अत्र अवगन्तव्यः। प्रकृते किं किम् अनुवर्तते इति व्याख्याता कथयिष्यति। व्याख्याता अग्रे कथयति अनयोरिति। मूले तत्र सूत्रार्थः उक्तः खलु। शेषपूर्णेन सूत्रार्थः उच्यमानः अस्ति। अनयोः कर्मकर्तरि न यक्। अनयोः नाम कयोः कुषिरञ्जोः। कौ तौ धातु कस्मिन् अर्थे इति व्याख्याता कथयन्नस्ति। कुशनिष्कर्षे रञ्जरागे इत्यनयोरित्यर्थः। सम्यक् इत्युच्यते। ततः कर्मकर्तरि इति सूत्रार्थः उक्तः खलु। अनयोः नाम कुषिरञ्जोः प्राचां कर्मकर्तरि न यक्। व्याख्याता कथयति अतः कर्मकर्तरि इत्यतः मण्डूकप्लुत्या तदनुवृत्तिरिति भावः। एवं खलु। न यक् न इत्युक्तं खलु। व्याख्याता कथयति न दुः स्नुनुमां यक्चिणोः इत्यतः नेति यगिति च अनुवर्तते।
यक्चिणोः इति तत्र यक् अपि अस्ति खलु, सोऽपि अनुवर्तते। तदाह न यग् इति मूले उक्तं खलु, न यक्। किन्तु शनिति एवं खलु, शन् तु सूत्रे एव अस्ति, किन्तु शन् परस्मैपदञ्च इत्यपि अस्ति, आत्मनेपदं नात्र भवति। तर्हि यग् विषये इत्यर्थः। यग् तर्हि यक् सार्वधातुलकारेषु भवति, अतः अयं शन् अपि यग् विषये तत्र तस्मिन् लकारे एव गत्वा उपस्थास्यते। एवं खलु। व्याख्याता कथयति एवञ्च यग् विषयादन्यत्र न शनः प्रवृत्तिः, नाम आर्धधातुकुलकारेषु शन् न भविष्यति। एवं खलु। अग्रे कथयति व्याख्याता न यग् इत्यनुक्त्वा शनः विधाने तु यग् विषयाद् अन्यत्र आर्धधातुकेऽपि शन् स्यादिति भावः। अतः न यक् इति वक्तव्यमेव, येन यकः विषये एव शनः प्रवृत्तिः स्यात् इति भावः। अग्रे कथयति प्राचाङ्ग्रहणाद् विकल्पः। प्राचाङ्ग्रहणं कृतम्, अतः अत्र विकल्पः ज्ञेयः इति भावः। मूले इतोपि कथयति, सूत्रार्थः उक्तः एव, किन्तु शन् परस्मैपदञ्च अग्रे आत्मनेपदापवादः, नाम आत्मनेपदत्वमत्र प्राप्तं भवति, परन्तु कर्मकर्तरि आत्मनेपदं खलु, परन्तु तस्य अपवादभूतम् इदं परस्मैपदविधानम् अत्र आरब्धं वर्तते इति भावः। एवं खलु। कर्मकर्तरि पूर्वम् आत्मनेपदविधानं दृष्टं खलु अस्माभिः। पच्यते ओदनेन, भिद्यते काष्ठेन, एवं खलु। तत्र कर्मवद्भावः भवति इति कृत्वा यदात्मनेपदजिणवदिटः स्युः इति पूर्वमुक्तं खलु, अतः सः विषयः मनसि स्थापनीयः। एवं खलु। तत्र कर्म, शुद्धं कर्म एव यदा कर्मवद्भावं प्राप्नोति तदा, शुद्धं कर्म एव यदा कर्मकर्तृत्वं प्राप्नोति तदा कर्मवद्भावः। असिश्छिनत्ति, काष्ठानि पचन्ति, तत्र तु करणभूताः असिकाष्ठादयः, अतः तत्र तु परस्मैपदत्वमेव भवति। सम्यक्। अग्रे कथयति प्राचाङ्ग्रहणाद्विकल्पः तदाह कुष्यति वा पादः इति। कुशनिष्कर्षे इति अस्ति खलु धातुः, अतः अग्रे पूरयति, उदाहरणवाक्यं पूरयति व्याख्याता, स्वयमेवेति शेषः, पादः कुष्यति स्वयमेव, पादः कुष्यति स्वयमेव। एवं खलु। कुष्यति इत्यत्र शन् परस्मैपदं च, कुष्यते इत्यत्र तु आत्मनेपदं। कथयति कुषणातिपादं देवदत्तः इति मुख्यकर्तृलकारे पादः कर्म। सम्यक्। तस्य पुरुषप्रयत्नम् अनपेक्षया कर्तृत्वविवक्षायां शनि परस्मैपदे च कुष्यति इति रूपम्। तदुभयाभावे यकि आत्मनेपदे च, एवं खलु, यगपि भवति आत्मनेपदत्वं च, कुष्यते इति रूपमिति भावः। यक्षणोः स्वरे विशेषः इति पूर्वमपि कदाचित् शङ्का यदि भवतां जाता स्यात्, अस्माभिः एकेन वार्तिकेन तत्र शन् विधानं कृतं खलु, सृजुज्योः शंस्तु यका एव निर्वाहः भवेत् खलु इत्येतत् यक्षणोः स्वरे विशेषः भवति। स च विशेषः स्वरप्रकरणे विस्तरेण अस्माभिः पठिष्यते। ततः कथयति शनि कुष्यन्ति वधूरित्यत्र शिप्शनोर्नित्यमिति नित्यन्नुम्। सम्यक्। यकि तु आच्छीनद्योर्नुम् इति विकल्पः स्यात् इति, इत्यपि अस्ति विशेषः। शनि कुष्यन्ति वधूः इत्यत्र शप्शनोर्नित्यनेन
नित्यतया नुं भवति। यक् यदि स्यात् तर्हि तु आच्छिन्नद्योर्नुम् इत्यनेन विकल्पः स्यात् इत्यपि प्रयोजनमस्ति यकः विधाने। एवं खलु। परन्तु स्वरे विशेषः एव अत्र ग्राह्यः, यतः यकः विकल्पः अस्ति खलु, तर्हि श्यन्नपि विकल्पतया लभ्यते खलु। अग्रिमम् उदाहरणं रञ्जधातोः उदाहरणं दीयते। किं कथयति? रज्जति रज्यते वा वस्त्रम् इत्यस्ति। कथयति? अन्तर्भावितरण्यर्थतायां दैवादिकत्वात् शनि रज्जति वस्त्रम् इति रज्जति वस्त्रम् इत्यत्र रञ्जयति इत्यर्थः। अन्तर्भावितण्यर्थः अस्ति अत्रापि, धातूनाम् अनेकार्थत्वादेव इति पूर्वं पठितमेव। मुख्ये कर्तरि लकारः, लः अर्थात् लकारः। कर्मणः कर्तृत्वविवक्षायां तु रज्जति रज्यते वा वस्त्रम् इति भवति इति भावः। एवं खलु। मुख्यकर्तरिलकारश्चेत् तर्हि तत्र तु रज्यति वस्त्रम् इत्येव। एवं खलु। किन्तु कर्मणः कर्तृत्वविवक्षायां नाम कर्मकर्तृत्वेन तु रज्जति रज्यते वा वस्त्रम् इति उदाहरणमत्र ज्ञेयं यद् मूले प्रदत्तमेव अस्ति इति भावः। कथयति? यगविषये तु नास्य प्रवृत्तिः, नाम यकः विषयः यः नास्ति, यकः अविषयः यगविषयः, तस्मिन् यगविषये सम्यक् तु न अस्य प्रवृत्तिः। अस्य कस्य? कुटिरञ्जोः प्राचां षन् परस्मैपदं च इत्येतस्य इति भावः। यगविषये तु नास्त्येवेति, नास्य प्रवृत्तिः, नास्त्येव इति नोक्तं, नास्त्येव नास्य न अस्य प्रवृत्तिः इत्युक्तम् अस्ति। व्याख्यातुः सविधः कदाचित् पाठभेदः भवितुमर्हति। यतः व्याख्यातः कथयन् अस्ति खलु यगविषये तु नास्त्येव इति, परन्तु मूले नास्त्येव इति न दृश्यते, नास्य प्रवृत्तिः इति दृश्यते। अस्तु, कथयति? यकं प्रतिषिध्य तत्स्थाने श्यनो विधिसामर्थ्यादिति भावः। अतः तर्हि यक् क्व न भवति इति चेत् आर्धधातुकलकारेषु यक् न भवति। अतः तत्र तु अस्य प्रवृत्तिः न भवति इति भावः। कोशीशीष्टेति रङ्क्षीष्ट लुङः एकमेकं रूपं दत्तं वर्तते। आशीर्लिङ्गः एकमेकं रूपं दत्तं वर्तते। आशीर्लिङ्गः तु आर्धधातुकलकारः, तदेव कथयति आर्धधातुकत्वेन यगविषयत्वान् नश्यन्। एवं खलु। अन्यथा कोशयीशीष्ट इति किमपि अनिष्टं रूपं भवति स्म। रङ्क्षयीशीष्ट इत्यत्रापि किमपि अनिष्टता प्रसरति स्म इति भावः। कथयति? तत्सन्नियोगशिष्टत्वात् परस्मैपदं च शनभावे सति न भवति इति भावः। एवं खलु। अतः एव अन्यथा कुष्यात् रज्यात् इति किमपि भवति स्म। अतः क्षन्नास्ति चेत् परस्मैपदत्वमपि नास्ति, आत्मनेपदत्वमेव भवति। अतः कोशीशीष्ट रङ्क्षीष्ट इति आत्मनेपदे एव रूपाणि सिद्ध्यन्ति। रङ्क्षीष्ट इत्येतस्मिन् विषये पृथक्तया व्याख्याता कथयन् अस्ति। रञ्जेः सीयुटि जस्य कुत्वेन गः तस्य चर्त्वेन कः अनुस्वारपरसवर्णम्। एषा प्रक्रिया पूर्वं पठिता एव अस्ति। कथयति? अत्र कर्मकर्तृप्रकरणे सर्वत्र पच्यते ओदनः स्वयमेव इति भिद्यते काष्ठं स्वयमेव इति स्वयं शब्दस्य आत्मना करणेन इत्यर्थः, न तु आत्मना कर्त्रा इति। एवं खलु। तथा सति कर्मण्येव लः स्यादिति णेरणौ इति सूत्रे कैयटे स्पष्टम्। एवं खलु। उदाहरणानि साधितानि खलु। पच्यते ओदनः स्वयमेव, भिद्यते काष्ठं स्वयमेव। स्वयं शब्दस्य आत्मना करणेन, नाम आत्मा अत्र करणभूतः स्वीक्रियते, न तु आत्मना कर्त्रा इति। आत्मा अत्र कर्तृभूतः नास्ति। एवं खलु। तथा सति कर्मण्येव लकारः, कर्मणि एव अत्र लकारः भवति
लः स्यादिति सूत्रे कैयटे स्पष्टमिति कैयटेन उक्तं वर्तते इति मूले अनुक्तोऽपि विचारः कश्चन अत्र उच्यमानः वर्तते। एवं खलु। विस्तरार्थं तु कैयटः द्रष्टव्यः। अग्रे कथयति व्याख्याता इति श्रीवासुदेवदीक्षितविदुषा विरचितायां सिद्धान्तकौमुदीव्याख्यायां बालमनोरमाख्यायां कर्मकर्तृक्रिया समाप्ता। मूले इति कर्मकर्तृत्तिङ् प्रकरणम्। एवञ्च मित्राणि, कर्मकर्तृत्तिङ् प्रकरणम् अस्माकं क्रमे अत्र सम्पन्नं भवति, सम्पन्नश्च भवति। अस्य प्रकरणस्य पञ्चमः अयं पाठः। इतः परं महतः अस्य तिङन्तप्रपञ्चस्य अन्तिमम् अवान्तरप्रकरणं लकारार्थप्रकरणम् अस्माकं क्रमे आरब्धं भविष्यति, कौमुदीक्रमे च। अतः तस्य आरम्भः अग्रिमपाठात् भविष्यति। वयम् अद्यतनपाठम् उपसंहरामः। श्रौत्रार्हन्ति चणैरूण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतराम्। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।